परमजी शक्तितः 2024 जून मासः सफलः अभवत्। अत एव मासिकं परम निवेदनः पप्रवा 1तः 8 पर्यन्तं परमं शरणं गच्छामि, हंसं शरणं गच्छामि, अद्वैतं शरणं गच्छामि, आनंदम शरणं गच्छामि, चरणम शरणं गच्छामि। हे परम जी, मुझ पर कृपा करो। सिर झुकाकर परम जी को नमस्कार करती हूँ। पप्रवा 9। परम जी अस्मिन् परम निवेदने स्वस्यं दिव्य शक्तिं ददातु। जून मासे मम कृते च पितृवाय कृते लाभप्रद कृत्वा। अस्मिन् मासे मम व्यवसाये, व्यापारे, कृषिक्षेत्रे, पशुपालने, नौकरीकार्ये अधिकां सफलतां ददातु। अहं स्वदेशं समृद्धं कर्तुम् इच्छामि। अधिकं धनम् आगच्छति, न्यूनः व्ययः तत्कुरु। धनस्य सम्यक् उपयोगः करणीयः। पितृवाय प्रचारः अहम् अपि व्ययं करिष्यामि। धनेन प्रगति तथा व्यापारे प्रगति कृत्वा अपि अहं परमजी सम्मुखे सर्वेषां पितृवाय कार्यकर्तॄणां सन्मुखे च सर्वदा विनयशीलः भविष्यति। तथा च पितृवाय कृते समयं गृह्णामि। चार्टर्ड अकाउण्टेण्ट् इत्यादयः मम पक्षे एव तिष्ठन्ति। अहम् आयवृद्धि पितृवाय कक्षायां भागं गृह्णात्। मम भौतिकविकासः शीघ्रं भवतु। मम लक्ष्याणि अतिक्रम्य मम स्थगितं कार्यं शीघ्रं सम्पादयतु। जून मासे यत् करोमि तत् अन्येषां कृते प्रेरयामि। तानि सर्वाणि मनोरथानि साकारं कुर्वन्तु, यशः ददातु। अहम् अतीव उत्तमं पितृवाय अभियानकः भवितुम् इच्छामि। अस्माभिः परमजीस्य प्राणिनः अन्वेष्टव्याः। मिशन समृद्धि पितृवाय शक्ति अंतर्गत मम क्षेत्रस्य अन्तः सप्ताहे 1तः 10 घण्टापर्यन्तं जनानां कृते गुड्लक् पप्रकार्ड् GLPC प्रदास्यामि। अहं प्रति बुधवासरे मासस्य अन्तिमदिने च मम प्रचारकार्यस्य सूचनां डॉक्टर अजिताय करिष्यामि। अहं कृषकान् वक्ष्यामि, पितृवाय शक्त्या अधिकं सस्यं भविष्यति, पशूनां दुग्धस्य वृद्धिः भविष्यति, गुणवत्ता वर्धते, महत् लाभः भविष्यति। साहसं ददातु। अपरिचितेभ्यः पितृवाय इत्यस्य प्रचारार्थ साहसं ददातु। पितृवाय इत्यस्य रक्षणं कुर्वन्तु। चोरान् दुष्टान् च वर्गात् दूरं स्थापयन्तु। अहं प्रामाणिकः, आज्ञाकारी, वीरः पितृवायकर्ता अस्मि। अन्येषाम् अपि करिष्यामि। जून मासे अस्मिन् ग्रीष्म ऋतौ शरीरं मनः च स्वस्थं भवति। रोगप्रतिरोधकशक्तिः च वर्धते। शिरोवेदना, फ्लू, मलेरिया, अतिसार इत्यादयः न भवेयुः। यदि आहताः भवन्ति तर्हि पप्रजलात् दूरं तिष्ठन्तु। अहं मासस्य अन्तिमे रविवासरे रोगनिवारण पितृवाय कक्षायां भागं गृह्णात्। मनः च मम कृते पितृवाय कृते सुखी कुरु। अहं नित्यं परमयोगं करिष्यामि। प्रतिदिनं 3 वारं परमयोगं च 3 वारं वा अधिकवारं विशेष परमयोगं च करिष्यामि। सद्बुद्धि वर्धयन्तु। सम्यक् शीघ्रं च निर्णयं कुर्वन्तु। अग्रे गच्छामि। मनसि दोषान् निष्कासयन्तु। परम ध्याने दिव्यः अनुभवः भवतु। ऊर्जावान् उत्साही च तिष्ठतु। न्यूनसमये अधिकं कार्यं कुर्वन्तु। मया जनहिताय पितृवाय सार्वजनिककार्यमपि कर्तव्यं। शुक्रवासरे परमजी ध्यान कक्षायां भागं गृह्णामि। जून मासे पितृवाय इत्यस्य तार्किक प्रचारार्थ विशेष बुद्धिं शक्तिं च ददातु। अहं जनान् वक्ष्यामि, तेषाम् ईश्वरं धर्म प्रति विश्वासं कुर्वन् भवः। परन्तु पितृवाय इत्यस्य शक्तिनां यत्किमपि लम्बितं कार्यं सम्पन्नं भविष्यति। व्याधितः मुक्तिं प्राप्स्यति।
आयस्य वृद्धिः च भविष्यति। दैनिकं च साप्ताहिकम् ऑनलाइन P3Y कक्षा P3Y THF अथवा अन्य शाखा चैनलेषु P3Y कक्षायां भागं गृह्यात्। सम्पूर्णदेशे विश्वे च विपत्तो वसन्तः जनानां कृते गुड्लक् पप्रकार्ड् अर्पयिष्यामि। परं योगं च पाठयिष्यामि। अहं जनान् P3Y इत्यस्य 3 महान् सूत्राणि वदन् एव भविष्यति। 1. सत्यं। P3Y कार्याणि सम्पादयति। विश्वे एतादृशी विधिः नास्ति यस्मिन् P3Y शक्तिः कार्यं न कृतवती। 2. पात्रता, प्रामाणिकता, आज्ञापालन, वीरता। हसन भव मां हसन भव। P3Y कक्षासु उपस्थिताः भवन्तु। उमरगामं गच्छन्तु। 3. जयघोष, उपदेशं विना मोक्षः नास्ति। मम कुले शान्ति सुखं च भवतु। मया अनावश्यकं क्रुद्धं न कर्तव्यं। बालकाः अग्रे गच्छन्ति, उत्तमाः भवन्ति, तेषां सम्यक् मार्गदर्शनं प्राप्नुवन्तु। उत्तमं सङ्गतिप्रदत्वम्। अध्ययनेषु स्मृतिशक्तिं वर्धयन्तु। परीक्षायाम् उत्तमाः अङ्काः प्राप्ताः। मम बुद्धिं ददातु। बालकां सम्यक् मूल्यानि ददातु। सत्यं शिक्षयतु। P3Y शिक्षयतु। अहं प्रतिदिनं कुशलं छात्रपरं निवेदनं पाठयिष्यामि। परं विद्यामन्त्रदीक्षां च प्रदास्यामि। गृहे धनवृद्धिहेतु परं लक्ष्मीमन्त्रदीक्षाम् अपि गृह्णामि। P3Y गर्भगीता पठिष्यति। पितृभ्यः शान्तिं ददातु। पितृदोष वास्तुदोष सर्वदोषहरे। पनोति ग्रहाणां दुष्प्रभावः। शत्रुस्य दुष्टदृष्टिः, हानिकारकसङ्गतिः, प्रेतात्माः, आर्थिकसमस्या, दुर्घटना, अग्निः, भूकम्पः, आंधी, तूफान, प्राकृतिक आपदाः, नकारात्मकविचाराः इत्यादिभ्यः बाधाभ्यः मम परिवारस्य च रक्षणं कुर्वन्तु। इदम् उमरगाम PDME यात्राकक्षायां भागं गृहीत्वा पितृदोषात् मुक्तिं प्राप्तुं सहायकं भवति। गम्भीरस्थितिः न उपद्यते। यदि आगच्छति तर्हि अहं P3Y शक्तिना सह पारं करिष्यामि। उमरगामे परमजीनां PDME शक्ति, कुंभ शक्ति, इच्छापूर्ति शक्ति स्थापितः अस्ति। उमरगाम P3Y केन्द्र गत्वा इच्छा शीघ्रं पूर्णा भवति। उमरगाम PDME अधिक P3Y शक्ति इच्छुक कट्टर P3Y कर्ता परमजी इत्यस्य आदेशानुसार निरन्तरं यात्रा करिष्यति। उमरगाम PDME यात्राकक्षा जून 16 रविवासरे प्रातः 9 वादने समुद्रतट पितृशान्ति परमयोग, प्रातः 10 वादने PDME केन्द्रकक्षा। अधिकं लाभं प्राप्तुम् अहं यथासम्भवः 2 दिवसतः 2 सप्ताहपर्यन्तम् उमरगाम नगरे तिष्ठामि। उमरगाम P3Y केन्द्र आगन्तु। मोबाइल नंबर +91 88 499 69887 सूचयिष्यति। अहं P3Y पञ्चाङ्गे लिखितान् सर्वान् उत्सववर्ग प्रेमेण आचरिष्यामि। परमजी महाशक्तिदिन तथा मासिक विद्यार्थी कक्षा जून 2, मासिक शिवरात्रि जून 4, अमावस्या जून 6, P3Y इंटरनेशनल क्लब स्थापना दिन, विश्व योग दिन एवं वट सावित्री जून 21। डॉक्टर अजितः यूट्यूबे 2-3 मिनिट् यावत् वीडियो मध्ये जनानां प्रश्नानाम् उत्तरं दत्तवान् अस्ति। अहं तत् पश्यामि। मई मासे भाविन कंसारा सूरततः
उमर्गांपर्यन्तम् उत्तमं PDME प्रचारपदयात्रायाः आयोजनं कृतवान्। यात्रायाम् अतीव उत्तमः P3Y प्रचारः अभवत्। अमीक्षा माता उमरगामे उत्तमं P3Y प्रचार प्रशिक्षणम् आयोजितवान्। अनेके P3Y कर्तारः प्रचार प्रशिक्षणं गृहीतवन्तः। तेभ्यः प्रेरणाम् अपि गृहीत्वा स्वक्षेत्रे P3Y प्रचारयात्रायाः आयोजनं करिष्यामि। मई मासस्य अन्ते डॉक्टर अजितः P3Y प्रचारभ्रमणार्थ UK गच्छति। भारते विदेशे च निवसन्तः P3Y कर्तारः अपि स्वदेशे P3Y प्रचारयात्रायाः आयोजनं कर्तुं शक्नुवन्ति। तत् लाभप्रदं भविष्यति। जून् मासस्य प्रारब्धपरमजि भवद्भ्यः अर्पणम्। मम भाग्यं भद्रं कुरु। एतदर्थम् एतत् मासिकं परं निवेदनं तस्य बहुप्रचारं कुर्वन्तु। अहम् अस्मिन् मासे उत्तमं कार्यं करिष्यामि। P3Y कर्मचारिणां सेवां करिष्यामि। तेषां सम्मानं करिष्यामि। सर्वेषां प्रति च उत्तमं व्यवहारं करिष्यामि। P3Y केन्द्रं स्वच्छं च स्थापयिष्यामि। अहं परमजीस्य आदेशम् अनुसृत्य करिष्यामि। वर्तमानसमये अपेक्षया अधिक सुखी, समृद्धं, शान्तं, स्वस्थं, रोगमुक्तम्, आनन्दितं, पराक्रमी, वीरं, विनयशीलं च मां कुरु। मम जून् मासस्य P3Y शक्तिशः श्रेष्ठं भवतु। आवश्यकतानुसार रोगे संकटे मार्गदर्शन हेतु डॉक्टर अजित मोबाइल +91 81 60 711 859 संपर्कं करिष्यति। पप्रवादसम् इच्छापूर्णत एव अहं परमजि प्रति धनं यस्मिन् मुद्रायां भवन्तः अर्जयन्ति राशिः भवन्तः निर्णयं कुर्वन्ति दास्यामि। अथवा परमजि 1 लीटर् जलं वा 1 पुष्पं वा अर्पयिष्यामि। पप्रवा 11 इच्छा पूर्णा भवति तदा अहं नूतनव्यक्ति प्रति गुड्लक् पप्रकार्ड् अर्पयिष्यामि। एकम् ऑनलाइन P3Y कक्षायां भागं गृह्यात्। P3Y वेबसाइट p3ythf.com इति स्थानं गमिष्यति। मम चमत्कारिकं P3Y अनुभवं वाट्सएप द्वारा 1-2 मिनिट् यावत् प्रेषयिष्यति। अहं P3Y परम ज्ञान पत्रिका द्वितीयवर्षस्य 3य अंक P3Y शक्ति से रोग निवारण हिंदी गुजराती मम गृहे तस्य आदेशं करिष्यति। अहं द्वितीयवर्षस्य कृते अस्याः पत्रिकायाः वार्षिक सदस्यता गृह्णामि। इति मासिक परम निवेदनं तस्य फलं च परमजि भवतः समर्पितः।